अथ श्री वटसावित्री स्तोत्रम्। पद्मपत्र समासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधरं देवं साक्ष्यश्रोत्रकमण्डलम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णाधर्मज्ञा साक्ष्यमालाकरां तथा। धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शचीलक्ष्मी त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वकृतं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्र समासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधरं देवं साक्ष्यश्रोत्रकमण्डलम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णाधर्मज्ञा साक्ष्यमालाकरां तथा। धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात्। त्वं गौरी त्वं शचीलक्ष्मी त्वं प्रभा चन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने। यन्मया दुष्कृतं सर्वकृतं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे। अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि। सावित्री च प्रसावित्री सततं ब्राह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा। त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते। पद्मपत्र समासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधरं देवं साक्ष्यश्रोत्रकमण्डलम्। वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णाधर्मज्ञा साक्ष्यमालाकरां तथा। धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै। वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम्। सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि
दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधरं देवं साक्ष्यश्रोत्रकमण्डलम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णाधर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणे तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधरं देवं साक्ष्यश्रोत्रकमण्डलम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णाधर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधरं देवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणे तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते
पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधर्मदेवं साक्ष्यश्रोत्रकमण्डलम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णा धर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधर्मदेवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वकृतं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्राह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधर्मदेवं साक्ष्यश्रोत्रकमण्डलम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णा धर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधर्मदेवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वकृतं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्राह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधर्मदेवं साक्ष्यश्रोत्रकमण्डलम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णा धर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधर्मदेवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि
दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधरं देवं साक्ष्यश्रोत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णाधर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधर्मदेवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधरं देवं साक्ष्यश्रोत्रकमण्डलं वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णाधर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधर्मदेवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्रह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते
पद्मपत्रसमासीनं ब्राह्मणं च चतुर्भुजाम् उपवीतधर्मदेवं साक्ष्यश्रोत्रकमण्डलम् वामोत्सङ्गता तस्य सावित्री ब्राह्मणः प्रिया आदित्यवर्णा धर्मज्ञा साक्ष्यमालाकरां तथा धर्मराजं पितृपतिं भूतानां कर्मसाक्षिणां कालदण्डधर्मदेवं महिषारूढमेव च चिन्तयामि च देवेशं सर्वप्राणिहिताय वै वीणां दधानं देवर्षि नारदं चिन्तयाम्यहम् सावित्री ब्रह्मगायत्री सर्वदा प्रियभाषिणी तेन सत्येन मां पाहि दुःखसंसारसागरात् त्वं गौरी त्वं शचीलक्ष्मीस्त्वं प्रभाचन्द्रमण्डले त्वमेव च जगन्मातास्त्वमुद्धरवरानने यन्मया दुष्कृतं सर्वकृतं जन्म शतैरपि भस्मीभवतु तत्सर्वम् अवैधव्यं च देहि मे अवियोगी यथा देव सावित्र्या सहितस्य ते अवियोगस्तथास्माकं भूयाज जन्मनि जन्मनि सावित्री च प्रसावित्री सततं ब्राह्मणः प्रिये पूजितास्मि द्विजः सर्वे स्त्रीभिर्मुनिगणैस्तथा त्रिसन्ध्यं देवी भूतानां वन्दनीयां सुशोभने मया दत्तं च पूजेयं त्वं गृहाण नमोऽस्तु ते।